दशकम् 82 प्रद्युम्नो रौक्मिणेयः सकलु तव कला शम्बरेणाहृतस्तं हत्वा रत्यासगाप्तो निजपुरमगरत् रुक्मिकन्यां च धन्यां तत्पुत्रो तानिरुद्धो गुणनिधिरवहत् रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गदस्त्वं न्यवधिमुसलिना रुक्म्यपि द्यूतवैरात् बाणस्य सा बलिसुतस्य सहस्रबाहोः मागेश्वरस्य मगिता दुहिता किलोषा त्वत्पौत्रमेण मणिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरगातुराभूत् योगिन्यतीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणानशेषान् तत्रानिरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुखमारमन्तं चैनं कथञ्जन बबन्धुषि सर्वबन्धौ श्रीनारदोक्ततदुदन्ददुरन्दरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्दाः पुरीपालशैलप्रिये दुहितृनाथोऽस्य भगवान् समं भूतव्रातैः यतु बलमशङ्कं निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहन्त्रा जगतिषे निरुद्धासि शास्त्रे मुमुहुषि तवास्त्रेण गिरिशे धृता भूता भीताः प्रमदकुलवीरा प्रमथिताः परास्कन्दत्स्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिबिदे चापाणां पञ्चशत्या प्रसभमुपगते छिन्नचापेतबाणे व्यर्थे याते समेतो ज्वरपतिरशनैः अज्वरी त्वज्वरेण ज्ञानी स्तुत्वा दत्त्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तर्ज्ञानबन्धोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः बाणं नानायुधोग्रं पुनरपि पतितं दर्पदोषात् वितन्वन् निर्लूणाशेषदोषं सपदि बुबुदुषा शङ्करेणोपगीतः तद्वाचाशिष्टभागो द्विदयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा दत्तमानो निजपुरमगमः सानिरुद्धसघोषः मुहुस्तावच्चक्रं वरुणमजयोऽनन्दहरणे यमं बालानीतौ दवदहनपाणे निलसकं विधिं वत्सस्तेये गिरिशमिगबाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते द्विजरुषागृगलासवबुर्धरं नृकनृपं त्रिदिवालयमापय निजजने द्विजभक्तिम् अनुत्तमाम् उपदिशन् पवनेश्वर पाहि मां श्रीहरये नमः।